क्षोणीकोण शतांश पालन कला दुर्वार गर्वानल क्षुभ्य क्षुद्र नरेन्द्र चाटुरचना धन्यान्न मन्यामहे देवं सेवितुमेव निश्चुनुमहे योऽसौ दयाळुः पुरा धारा मुष्टिमुचे कुचेलमुनये दत्ते स्म वित्तेशताम् शिलं किमनलं भवेदनलमौदरं बाधितम् पयः प्रसृतिपूरकं किमुनधारकं सारसम् अयत्रमनवल्लकं पथिपटच्चरं कच्चरं भजन्ति विबुधा मुधाह्यः कुक्षितः कुक्षितः ज्वलतु जलधिक्रोड क्रीडत् कृपीड भवप्रभा प्रतिभटपटज्वाला मालाकुलो जठरानलः तृणमपि वयं सायं सम्फुल्लमल्लिमतल्लिका परिमलमुचावाचा याचामहे न महेश्वरान् दुरीश्वरद्वार बहिर्वितद्दिगा दुरासिकायै रचितो यवञ्जलिः यदञ्जनाभं निरपायमस्ति मे धनञ्जयस्यन्दनभूषणन्धरम् शरीरपतमावधि प्रभुनिषेवणापादनात् अबिन्धन धनञ्जय प्रसमदं धनं दन्धनं धनञ्जय विवर्धनं धनमुदूढ गोवर्धनं सुसाधनमवाधनं सुमनसां समाराधनं नास्ति पित्रार्जितं किञ्चित् न मया किञ्चिदार्जितम् अस्ति मे हस्तिशैलाग्रे वस्तुपैतामहं धनम् नास्ति पित्रार्जितं किञ्चित् न मया किञ्चिदार्जितम् अस्ति मे हस्तिशैलाग्रे वस्तुपैतामहं धनम्